सर्वत्र गोविंद नाम संकीर्तनम गोविंद गोविंद दशम 22 अजामिल मोक्ष श्लोक 6-11 भवन्तु पापानि भवन्तु पापानि भवन्तु पापानि कथं तु निष्कृते कथं तु निष्कृते कथं तु निष्कृते कृते विभो कृते विभो कृते विभो दण्डनमस्ति पण्डिताः दण्डनमस्ति पण्डिताः दण्डनमस्ति पण्डिताः न निष्कृति किम् न निष्कृति किम् न निष्कृति किम् विदिता भवादृशाम् विदिता भवादृशाम् विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे इति प्रभो त्वत्पुरुषा बभाषिरे इति प्रभो त्वत्पुरुषा बभाषिरे भवन्तु पापानि कथं तु निष्कृतेः कृते विभो दण्डनमस्ति पण्डिता न निष्कृति किं विदिता भवादृशा इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां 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 विहिताव्रतादयः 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 पुनन्ति पापं पुनन्ति पापं पुनन्ति पापं नदुनन्ति वासनां ननुनन्ति वासनां ननुनन्ति वासनां अनन्तसेवातु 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 निकृन्तति द्वयीं निकृन्तति द्वयीं निकृन्तति द्वयीं इति प्रभो त्वत्पुरुषा बभाषिरे इति प्रभो त्वत्पुरुषा बभाषिरे इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां विहितावृतादयः पुनन्ति पापं नलुनन्ति वासनां अनन्तसेवातु निकृन्तति द्वयीं इति प्रभो तत्पुरुषा बभाषिरे अनेन भो अनेन भो अनेन भो जन्म सहस्रकोटिभिः जन्म सहस्रकोटिभिः जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि कृतेषु पापेष्वपि कृतेषु पापेष्वपि निष्कृति कृता निष्कृति कृता निष्कृति कृता यदग्रही नाम यदग्रही नाम यदग्रही नाम भयाकुलो हरेः भयाकुलो हरेः भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे इति प्रभो त्वत्पुरुषा बभाषिरे इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भो
जन्म सहस्र कोटि कृतेषु पापेषु अपि निष्कृतिकृता यदग्रही नाम भयाकुलो हरेः इति प्रभो तत्पुरुषा बभाषिरे। नृणाम बुद्ध्यापि मुकुन्दकीर्तनम् दहत्यगौघान् महिमास्यतादृशः यदौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्दकीर्तनम् दहत्यगौघान् महिमास्यतादृशः यताग्निरेधांसि यतौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे। इति रितैर्याम्य भटैरपाश्रुते इति रितैर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ इति रितैर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवस्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ। स्वकिङ्करावेदन शङ्कितोऽयमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयवृत्त्यान् अशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम्।
स्वकिंकर वेदन संकितो यमः त्वदंग्रि भक्तेषु न गम्यतामिति स्वकीय वृत्यानसि शिक्षदुच्चकैः सदेव वातालयनात पाहि माम्। सर्वत्र गोविंद नाम संकीर्तनम्। गोविंद गोविंद। लाइक शेयर एंड सब्सक्राइब टू आन्मीक सारन।